गजाननं कपिध्वजम्बूफलसारभक्षणं उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं मूषिकवाहन मोदकस्त चामरकर्ण विलम्बितसूत्र वामनरूप महेश्वरपुत्र विघ्नविनायक पादनमस्ते। नंदीश्वर नमस्तभ्यं सांबानंदप्रदायक महादेवेश सेवार्थम अनुज्ञां धातुमर्षि गांगेयं वह्निगर्भं शरवणजनितं ज्ञानसिद्धिं कुमारं ब्रह्मण्यं स्कन्ददेवं रुद्रतेजस्वरूपं सेनान्यं तारकघ्नं कुर्मचलमतिं कार्तिकेयं षडाश्यं सुब्रह्मण्यं मयूरध्वजरथसहितं देवदेवं नमामि। शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चभद्रं त्रिनेत्रं दक्षभागे वहन्तं नागं पाशं जघण्टां प्रलयहतं नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। नमस्ते नमस्ते महादेव शंभो, नमस्ते नमस्ते दयासार सिंधो, नमस्ते नमस्ते महेश अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर। मुक्ता कुन्देन्दुगौरीं मणिमयमुकुटां रक्तटाटङ्कयुक्ताम् अक्षस्रक्पुष्पहस्ताम् अभयवरकरां चन्द्रचूडां त्रिनेत्रां नानालङ्कारयुक्तं सुरमकुटमणिज्योतितस्वर्णपीठां सानन्दा सुप्रसन्नां त्रिभुवनजननी चेतसा चिन्तयामि। दुर्गा संत्रायते देवी दुर्गेत गच्छते प्रबध्ये शरणं देवी दुम दुर्गे दुरितं हरः। जयच्छेद बलो राम अश्वश्च महाबलः राजा जेति सुग्रीवो राघवेणाभिपालितः नाशोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनुमान् शत्रुसंज्ञानः निहन्ता मारुतात्मजः। गजाननं कपिध्वजम्बूफलसारभक्षणं उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं मूषिकवाहन मोदकस्त चामरकर्ण विलम्बितसूत्र वामनरूप महेश्वरपुत्र विघ्नविनायक पादनमस्ते। नंदीश्वर नमस्तभ्यं सांबानंदप्रदायक महादेवेश सेवार्थम अनुज्ञां धातुमर्षि गांगेयं वह्निगर्भं शरवणजनितं ज्ञानसिद्धिं कुमारं ब्रह्मण्यं स्कन्ददेवं रुद्रतेजस्वरूपं सेनान्यं तारकघ्नं कुर्मचलमतिं कार्तिकेयं षडाश्यं सुब्रह्मण्यं मयूरध्वजरथसहितं देवदेवं नमामि। शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चभद्रं त्रिनेत्रं दक्षभागे वहन्तं नागं पाशं जघण्टां प्रलयहतं नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। नमस्ते नमस्ते महादेव शंभो, नमस्ते नमस्ते दयासार सिंधो, नमस्ते नमस्ते महेश अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर। मुक्ता कुन्देन्दुगौरीं मणिमयमुकुटां रक्तटाटङ्कयुक्ताम् अक्षस्रक्पुष्पहस्ताम् अभयवरकरां चन्द्रचूडां त्रिनेत्रां नानालङ्कारयुक्तं सुरमकुटमणिज्योतितस्वर्णपीठां सानन्दा सुप्रसन्नां त्रिभुवनजननी चेतसा चिन्तयामि। दुर्गा संत्रायते देवी दुर्गेत गच्छते प्रबध्ये शरणं देवी दुम दुर्गे दुरितं हरः। जयच्छेद बलो राम अश्वश्च महाबलः राजा जेति सुग्रीवो राघवेणाभिपालितः नाशोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनुमान् शत्रुसंज्ञानः निहन्ता मारुतात्मजः। गजाननं कपिध्वजम्बूफलसारभक्षणं
उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं मूषिकवाहन मोदकस्त चामरकर्ण विलम्बितसूत्र वामनरूप महेश्वरपुत्र विघ्नविनायक पादनमस्ते नन्दीश्वर नमस्तुभ्यं साम्बानन्दप्रदायक महादेवेश सेवार्थम् अनुज्ञां धातुमर्षि गाङ्गेयं वह्निगर्भं शरवणजनितं ज्ञानशक्तिं कुमारं ब्रह्मण्यं स्कन्ददेवं रुद्रतेजस्वरूपं सेनान्यं तारकघ्नं कुर्मचलमतिं कार्तिकेयं षडाशं सुब्रह्मण्यं मयूरध्वजरथसहितं देवदेवं नमामि शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चभद्रं त्रिनेत्रं दक्षभागे वहन्तं नागं पाशं जघण्टां प्रलयहतं नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि नमस्ते नमस्ते महादेव शम्भो नमस्ते नमस्ते दयासारसिन्धो नमस्ते नमस्ते महेश अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर मुक्ता कुन्देन्दुगौरीं मणिमयमुकुटां रक्तटाटङ्कयुक्ताम् अक्षस्रक्पुष्पहस्ताम् अभयवरकरां चन्द्रचूडां त्रिनेत्रां नानालङ्कारयुक्तं सुरमकुटमणिज्योतितस्वर्णपीठां सानन्दा सुप्रसन्नां त्रिभुवनजननी चेतसा चिन्तयामि दुर्गा सन्त्रायते देवी दुर्गेति गच्छते प्रबध्ये शरणं देवी दुं दुर्गे दुरितं हरः जयच्छति बलो राम अश्वश्च महाबलः राजा जेति सुग्रीवो राघवेणाभिपालितः नाशोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनुमान् शत्रुसंज्ञान निहन्ता मारुतात्मजः गजाननं कपिध्वजम्बूफलसारभक्षणम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं मूषिकवाहन मोदकस्त चामरकर्ण विलम्बितसूत्र वामनरूप महेश्वरपुत्र विघ्नविनायक पादनमस्ते नन्दीश्वर नमस्तुभ्यं साम्बानन्दप्रदायक महादेवेश सेवार्थम् अनुज्ञां धातुमर्षि गाङ्गेयं वह्निगर्भं शरवणजनितं ज्ञानशक्तिं कुमारं ब्रह्मण्यं स्कन्ददेवं रुद्रतेजस्वरूपं सेनान्यं तारकघ्नं कुर्मचलमतिं कार्तिकेयं षडाशं सुब्रह्मण्यं मयूरध्वजरथसहितं देवदेवं नमामि शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चभद्रं त्रिनेत्रं दक्षभागे वहन्तं नागं पाशं जघण्टां प्रलयहतं नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि नमस्ते नमस्ते महादेव शम्भो नमस्ते नमस्ते दयासारसिन्धो नमस्ते नमस्ते महेश अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर मुक्ता कुन्देन्दुगौरीं मणिमयमुकुटां रक्तटाटङ्कयुक्ताम् अक्षस्रक्पुष्पहस्ताम् अभयवरकरां चन्द्रचूडां त्रिनेत्रां नानालङ्कारयुक्तं सुरमकुटमणिज्योतितस्वर्णपीठां सानन्दा सुप्रसन्नां त्रिभुवनजननी चेतसा चिन्तयामि दुर्गा सन्त्रायते देवी दुर्गेति गच्छते प्रबध्ये शरणं देवी दुं दुर्गे दुरितं हरः जयच्छति बलो राम अश्वश्च महाबलः राजा जेति सुग्रीवो राघवेणाभिपालितः नाशोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनुमान् शत्रुसंज्ञान निहन्ता मारुतात्मजः गजाननं कपिध्वजम्बूफलसारभक्षणम् उमासुतं शोकविनाशकारणं
नमामि विघ्नेश्वरपादपङ्कजं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं मूषिकवाहन मोदकस्त चामरकर्ण विलम्बितसूत्र वामनरूप महेश्वरपुत्र विघ्नविनायक पादनमस्ते नन्दीश्वर नमस्तुभ्यं साम्बानन्दप्रदायक महादेवेश सेवार्थम् अनुज्ञां धातुमर्षि गाङ्गेयं वह्निगर्भं शरवणजनितं ज्ञानशक्तिं कुमारं ब्रह्मण्यं स्कन्ददेवं रुद्रतेजस्वरूपं सेनान्यं तारकघ्नं कुर्मचर्मतिं कार्तिकेयं षडाशं सुब्रह्मण्यं मयूरध्वजरथसहितं देवदेवं नमामि शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चभद्रं त्रिनेत्रं दक्षभागे वहन्तं नागं पाशं जघण्टां प्रलयहतं नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि नमस्ते नमस्ते महादेव शम्भो नमस्ते नमस्ते दयासारसिन्धो नमस्ते नमस्ते महेश अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर मुक्ता कुन्देन्दुगौरीं मणिमयमुकुटां रक्तटाटङ्कयुक्ताम् अक्षस्रक्पुष्पहस्ताम् अभयवरकरां चन्द्रचूडां त्रिनेत्रां नानालङ्कारयुक्तं सुरमकुटमणिज्योतितस्वर्णपीठां सानन्दां सुप्रसन्नां त्रिभुवनजननी चेतसा चिन्तयामि दुर्गा सन्त्रायते देवी दुर्गेति गच्छते प्रपद्ये शरणं देवी दुं दुर्गे दुरितं हरः जयच्छति बलो रामो अश्वश्च महाबलः राजा जेति सुग्रीवो राघवेणाभिपालितः नाशोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनुमान् शत्रुसंज्ञान निहन्ता मारुतात्मजः गजाननं कपिध्वजम्बूफलसारभक्षणं उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं मूषिकवाहन मोदकस्त चामरकर्ण विलम्बितसूत्र वामनरूप महेश्वरपुत्र विघ्नविनायक पादनमस्ते नन्दीश्वर नमस्तुभ्यं साम्बानन्दप्रदायक महादेवेश सेवार्थम् अनुज्ञां धातुमर्षि गाङ्गेयं वह्निगर्भं शरवणजनितं ज्ञानशक्तिं कुमारं ब्रह्मण्यं स्कन्ददेवं रुद्रतेजस्वरूपं सेनान्यं तारकघ्नं कुर्मचर्मतिं कार्तिकेयं षडाशं सुब्रह्मण्यं मयूरध्वजरथसहितं देवदेवं नमामि शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चभद्रं त्रिनेत्रं दक्षभागे वहन्तं नागं पाशं जघण्टां प्रलयहतं नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि नमस्ते नमस्ते महादेव शम्भो नमस्ते नमस्ते दयासारसिन्धो नमस्ते नमस्ते महेश अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर मुक्ता कुन्देन्दुगौरीं मणिमयमुकुटां रक्तटाटङ्कयुक्ताम् अक्षस्रक्पुष्पहस्ताम् अभयवरकरां चन्द्रचूडां त्रिनेत्रां नानालङ्कारयुक्तं सुरमकुटमणिज्योतितस्वर्णपीठां सानन्दां सुप्रसन्नां त्रिभुवनजननी चेतसा चिन्तयामि दुर्गा सन्त्रायते देवी दुर्गेति गच्छते प्रपद्ये शरणं देवी दुं दुर्गे दुरितं हरः जयच्छति बलो रामो अश्वश्च महाबलः राजा जेति सुग्रीवो राघवेणाभिपालितः नाशोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनुमान् शत्रुसंज्ञान निहन्ता मारुतात्मजः गजाननं कपिध्वजम्बूफलसारभक्षणम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजं
सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं मूषिकवाहन मोदकस्त चामरकर्ण विलम्बितसूत्र वामनरूप महेश्वरपुत्र विघ्नविनायक पादनमस्ते नन्दीश्वर नमस्तुभ्यं साम्बानन्दप्रदायक महादेवेश सेवार्थम् अनुज्ञां धातुमर्षि गाङ्गेयं वह्निगर्भं शरवणजनितं ज्ञानशक्तिं कुमारं ब्रह्मण्यं स्कन्ददेवं रुद्रतेजस्वरूपं सेनान्यं तारकघ्नं कुर्मचलमतिं कार्तिकेयं षडाश्यं सुब्रह्मण्यं मयूरध्वजरथसहितं देवदेवं नमामि शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चभद्रं त्रिनेत्रं दक्षभागे वहन्तं नागं पाशं जघण्टां प्रलयहतं नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि नमस्ते नमस्ते महादेव शम्भो नमस्ते नमस्ते दयासारसिन्धो नमस्ते नमस्ते महेश अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर मुक्ता कुन्देन्दुगौरीं मणिमयमुकुटां रक्तटाटङ्कयुक्ताम् अक्षस्रक्पुष्पहस्ताम् अभयवरकरां चन्द्रचूडां त्रिनेत्रां नानालङ्कारयुक्तं सुरमकुटमणिज्योतितस्वर्णपीठां सानन्दा सुप्रसन्नां त्रिभुवनजननी चेतसा चिन्तयामि दुर्गा सन्त्रायते देवी दुर्गेति गच्छते प्रपद्ये शरणं देवी दुं दुर्गे दुरितं हरः जयच्छति बलो राम अश्वश्च महाबलः राजा जेति सुग्रीवो राघवेणाभिपालितः नाशोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनुमान् शत्रुसंज्ञान निहन्ता मारुतात्मजः गजाननं कपिध्वजम्बूफलसारभक्षणम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं मूषिकवाहन मोदकस्त चामरकर्ण विलम्बितसूत्र वामनरूप महेश्वरपुत्र विघ्नविनायक पादनमस्ते नन्दीश्वर नमस्तुभ्यं साम्बानन्दप्रदायक महादेवेश सेवार्थम् अनुज्ञां धातुमर्षि गाङ्गेयं वह्निगर्भं शरवणजनितं ज्ञानशक्तिं कुमारं ब्रह्मण्यं स्कन्ददेवं रुद्रतेजस्वरूपं सेनान्यं तारकघ्नं कुर्मचलमतिं कार्तिकेयं षडाश्यं सुब्रह्मण्यं मयूरध्वजरथसहितं देवदेवं नमामि शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चभद्रं त्रिनेत्रं दक्षभागे वहन्तं नागं पाशं जघण्टां प्रलयहतं नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि नमस्ते नमस्ते महादेव शम्भो नमस्ते नमस्ते दयासारसिन्धो नमस्ते नमस्ते महेश अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर मुक्ता कुन्देन्दुगौरीं मणिमयमुकुटां रक्तटाटङ्कयुक्ताम् अक्षस्रक्पुष्पहस्ताम् अभयवरकरां चन्द्रचूडां त्रिनेत्रां नानालङ्कारयुक्तं सुरमकुटमणिज्योतितस्वर्णपीठां सानन्दा सुप्रसन्नां त्रिभुवनजननी चेतसा चिन्तयामि दुर्गा सन्त्रायते देवी दुर्गेति गच्छते प्रपद्ये शरणं देवी दुं दुर्गे दुरितं हरः जयच्छति बलो राम अश्वश्च महाबलः राजा जेति सुग्रीवो राघवेणाभिपालितः नाशोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनुमान् शत्रुसंज्ञान निहन्ता मारुतात्मजः गजाननं कपिध्वजम्बूफलसारभक्षणम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं
सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं मूषिकवाहन मोदकस्त चामरकर्ण विलम्बितसूत्र वामनरूप महेश्वरपुत्र विघ्नविनायक पादनमस्ते नन्दीश्वर नमस्तुभ्यं साम्बानन्दप्रदायक महादेवेश सेवार्थम् अनुज्ञां धातुमर्षि गाङ्गेयं वह्निगर्भं शरवणजनितं ज्ञानशक्तिं कुमारं ब्रह्मण्यं स्कन्ददेवं रुद्रतेजस्वरूपं सेनान्यं तारकघ्नं कुर्मचलमतिं कार्तिकेयं षडाश्यं सुब्रह्मण्यं मयूरध्वजरथसहितं देवदेवं नमामि शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चभद्रं त्रिनेत्रं दक्षभागे वहन्तं नागं पाशं जघण्टां प्रलयहतं नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि नमस्ते नमस्ते महादेव शम्भो नमस्ते नमस्ते दयासारसिन्धो नमस्ते नमस्ते महेश अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर मुक्ता कुन्देन्दुगौरीं मणिमयमुकुटां रक्तटाटङ्कयुक्ताम् अक्षस्रक्पुष्पहस्ताम् अभयवरकरां चन्द्रचूडां त्रिनेत्रां नानालङ्कारयुक्तं सुरमकुटमणिज्योतितस्वर्णपीठां सानन्दा सुप्रसन्नां त्रिभुवनजननी चेतसा चिन्तयामि दुर्गा सन्त्रायते देवी दुर्गेति गच्छते प्रबध्ये शरणं देवी दुं दुर्गे दुरितं हरः जयच्छति बलो रामो अश्वश्च महाबलः राजा जेति सुग्रीवो राघवेणाभिपालितः नाशोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनुमान् शत्रुसंज्ञाना निहन्ता मारुतात्मजः गजाननं कपिध्वजम्बूफलसारभक्षणम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं मूषिकवाहन मोदकस्त चामरकर्ण विलम्बितसूत्र वामनरूप महेश्वरपुत्र विघ्नविनायक पादनमस्ते नन्दीश्वर नमस्तुभ्यं साम्बानन्दप्रदायक महादेवेश सेवार्थम् अनुज्ञां धातुमर्षि गाङ्गेयं वह्निगर्भं शरवणजनितं ज्ञानशक्तिं कुमारं ब्रह्मण्यं स्कन्ददेवं रुद्रतेजस्वरूपं सेनान्यं तारकघ्नं कुर्मचलमतिं कार्तिकेयं षडाश्यं सुब्रह्मण्यं मयूरध्वजरथसहितं देवदेवं नमामि शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चभद्रं त्रिनेत्रं दक्षभागे वहन्तं नागं पाशं जघण्टां प्रलयहतं नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि नमस्ते नमस्ते महादेव शम्भो नमस्ते नमस्ते दयासारसिन्धो नमस्ते नमस्ते महेश अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर मुक्ता कुन्देन्दुगौरीं मणिमयमुकुटां रक्तटाटङ्कयुक्ताम् अक्षस्रक्पुष्पहस्ताम् अभयवरकरां चन्द्रचूडां त्रिनेत्रां नानालङ्कारयुक्तं सुरमकुटमणिज्योतितस्वर्णपीठां सानन्दा सुप्रसन्नां त्रिभुवनजननी चेतसा चिन्तयामि दुर्गा सन्त्रायते देवी दुर्गेति गच्छते प्रबध्ये शरणं देवी दुं दुर्गे दुरितं हरः जयच्छति बलो रामो अश्वश्च महाबलः राजा जेति सुग्रीवो राघवेणाभिपालितः नाशोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनुमान् शत्रुसंज्ञाना निहन्ता मारुतात्मजः गजाननं कपिध्वजम्बूफलसारभक्षणम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं
मूषकवाहन मोदकस्त चाम्रकर्ण विलम्बितसूत्र वामनरूप महेश्वरपुत्र विघ्नविनायक पादनमस्ते। नन्दीश्वर नमस्तुभ्यं साम्बानन्दप्रदायक महादेवेश सेवार्थम् अनुज्ञां धातुमर्षि। गाङ्गेयं वह्निगर्भं शरवणजनितं ज्ञानसिद्धिं कुमारं ब्रह्मण्यं स्कन्ददेवं रुद्रतेजस्वरूपं सेनान्यं तारकघ्नं कुर्मचर्मतिं कार्तिकेयं षडाश्यं सुब्रह्मण्यं मयूरध्वजरथसहितं देवदेवं नमामि। शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चभद्रं त्रिनेत्रं दक्षभागे वहन्तं नागं पाशञ्चघण्टां प्रलयहतं नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। नमस्ते नमस्ते महादेव शम्भो, नमस्ते नमस्ते दयासारसिन्धो, नमस्ते नमस्ते महेश, अन्यथा शरणं नास्ति, त्वमेव शरणं मम, तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर। मुक्ता कुन्देन्दुगौरीं मणिमयमुकुटां रक्तटाटङ्कयुक्ताम् अक्षस्रक्पुष्पहस्ताम् अभयवरकरां चन्द्रचूडां त्रिनेत्रां नानालङ्कारयुक्तं सुरमकुटमणिज्योतितस्वर्णपीठां सानन्दा सुप्रसन्नां त्रिभुवनजननी चेतसा चिन्तयामि। दुर्गा सन्त्रायते देवी दुर्गेति कथ्यते, प्रपद्ये शरणं देवी दुं दुर्गे दुरितं हरः। जयेच्छति बलो रामो अश्वश्च महाबलः, राजा जेति सुग्रीवो राघवेणाभिपालितः। दासोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः, हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। गजाननं कपिध्वजम्बूफलसारभक्षणं उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं। मूषकवाहन मोदकस्त चाम्रकर्ण विलम्बितसूत्र वामनरूप महेश्वरपुत्र विघ्नविनायक पादनमस्ते। नन्दीश्वर नमस्तुभ्यं साम्बानन्दप्रदायक महादेवेश सेवार्थम् अनुज्ञां धातुमर्षि। गाङ्गेयं वह्निगर्भं शरवणजनितं ज्ञानसिद्धिं कुमारं ब्रह्मण्यं स्कन्ददेवं रुद्रतेजस्वरूपं सेनान्यं तारकघ्नं कुर्मचर्मतिं कार्तिकेयं षडाश्यं सुब्रह्मण्यं मयूरध्वजरथसहितं देवदेवं नमामि। शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चभद्रं त्रिनेत्रं दक्षभागे वहन्तं नागं पाशञ्चघण्टां प्रलयहतं नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। नमस्ते नमस्ते महादेव शम्भो, नमस्ते नमस्ते दयासारसिन्धो, नमस्ते नमस्ते महेश, अन्यथा शरणं नास्ति, त्वमेव शरणं मम, तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर। मुक्ता कुन्देन्दुगौरीं मणिमयमुकुटां रक्तटाटङ्कयुक्ताम् अक्षस्रक्पुष्पहस्ताम् अभयवरकरां चन्द्रचूडां त्रिनेत्रां नानालङ्कारयुक्तं सुरमकुटमणिज्योतितस्वर्णपीठां सानन्दा सुप्रसन्नां त्रिभुवनजननी चेतसा चिन्तयामि। दुर्गा सन्त्रायते देवी दुर्गेति कथ्यते, प्रपद्ये शरणं देवी दुं दुर्गे दुरितं हरः। जयेच्छति बलो रामो अश्वश्च महाबलः, राजा जेति सुग्रीवो राघवेणाभिपालितः। दासोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः, हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। गजाननं कपिध्वजम्बूफलसारभक्षणम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं। मूषकवाहन मोदकस्त चाम्रकर्ण
विलम्बितसूत्र वामनरूप महेश्वरपुत्र विघ्नविनायक पादनमस्ते। नन्दीश्वर नमस्तुभ्यं साम्बानन्दप्रदायक महादेवेश सेवार्थम् अनुज्ञां धातुमर्षि। गाङ्गेयं वह्निगर्भं शरवणजनितं ज्ञानशक्तिं कुमारं ब्रह्मण्यं स्कन्ददेवं रुद्रतेजस्वरूपं सेनान्यं तारकघ्नं कुर्मचलमतिं कार्तिकेयं षडाश्यं सुब्रह्मण्यं मयूरध्वजरथसहितं देवदेवं नमामि। शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चभद्रं त्रिनेत्रं दक्षभागे वहन्तं नागं पाशं जघण्टां प्रलयहतं नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। नमस्ते नमस्ते महादेव शम्भो, नमस्ते नमस्ते दयासार सिन्धो, नमस्ते नमस्ते महेश अन्यथा शरणं नास्ति। त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर। मुक्ता कुन्देन्दुगौरीं मणिमयमुकुटां रक्तटाटङ्कयुक्ताम् अक्षस्रक्पुष्पहस्ताम् अभयवरकरां चन्द्रचूडां त्रिनेत्रां नानालङ्कारयुक्तं सुरमकुटमणिज्योतितस्वर्णपीठां सानन्दा सुप्रसन्नां त्रिभुवनजननी चेतसा चिन्तयामि। दुर्गा सन्त्रायते देवी दुर्गेति कथ्यते, प्रबध्ये शरणं देवी दुं दुर्गे दुरितं हरः। जयेच्छति बलो रामो अश्वश्च महाबलः, राजा जेति सुग्रीवो राघवेणाभिपालितः। नासोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः, हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। गजाननं कपिध्वजम्बूफलसारभक्षणं उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं मूषकवाहन मोदकस्त चामरकर्ण विलम्बितसूत्र वामनरूप महेश्वरपुत्र विघ्नविनायक पादनमस्ते। नन्दीश्वर नमस्तुभ्यं साम्बानन्दप्रदायक महादेवेश सेवार्थम् अनुज्ञां धातुमर्षि। गाङ्गेयं वह्निगर्भं शरवणजनितं ज्ञानशक्तिं कुमारं ब्रह्मण्यं स्कन्ददेवं रुद्रतेजस्वरूपं सेनान्यं तारकघ्नं कुर्मचलमतिं कार्तिकेयं षडाश्यं सुब्रह्मण्यं मयूरध्वजरथसहितं देवदेवं नमामि। शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चभद्रं त्रिनेत्रं दक्षभागे वहन्तं नागं पाशं जघण्टां प्रलयहतं नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। नमस्ते नमस्ते महादेव शम्भो, नमस्ते नमस्ते दयासार सिन्धो, नमस्ते नमस्ते महेश अन्यथा शरणं नास्ति। त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर। मुक्ता कुन्देन्दुगौरीं मणिमयमुकुटां रक्तटाटङ्कयुक्ताम् अक्षस्रक्पुष्पहस्ताम् अभयवरकरां चन्द्रचूडां त्रिनेत्रां नानालङ्कारयुक्तं सुरमकुटमणिज्योतितस्वर्णपीठां सानन्दा सुप्रसन्नां त्रिभुवनजननी चेतसा चिन्तयामि। दुर्गा सन्त्रायते देवी दुर्गेति कथ्यते, प्रबध्ये शरणं देवी दुं दुर्गे दुरितं हरः। जयेच्छति बलो रामो अश्वश्च महाबलः, राजा जेति सुग्रीवो राघवेणाभिपालितः। नासोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः, हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। गजाननं कपिध्वजम्बूफलसारभक्षणम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं मूषकवाहन मोदकस्त चामरकर्ण विलम्बितसूत्र वामनरूप
महेश्वरपुत्र विघ्नविनायक पादनमस्ते। नन्दीश्वर नमस्तुभ्यं साम्बानन्दप्रदायक महादेवेश सेवार्थम् अनुज्ञां धातुमर्षि। गाङ्गेयं वह्निगर्भं शरवणजनितं ज्ञानशक्तिं कुमारं ब्रह्मण्यं स्कन्ददेवं रुद्रतेजस्वरूपं सेनान्यं तारकघ्नं कुर्मचलमतिं कार्तिकेयं षडाशं सुब्रह्मण्यं मयूरध्वजरथसहितं देवदेवं नमामि। शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चभद्रं त्रिनेत्रं दक्षभागे वहन्तं नागं पाशं जघण्टां प्रलयहतं नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। नमस्ते नमस्ते महादेव शम्भो, नमस्ते नमस्ते दयासारसिन्धो, नमस्ते नमस्ते महेश, अन्यथा शरणं नास्ति, त्वमेव शरणं मम, तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर। मुक्ता कुन्देन्दुगौरीं मणिमयमुकुटां रक्तटाटङ्कयुक्ताम् अक्षस्रक्पुष्पहस्ताम् अभयवरकरां चन्द्रचूडां त्रिनेत्रां नानालङ्कारयुक्तं सुरमकुटमणिज्योतितस्वर्णपीठां सानन्दा सुप्रसन्नां त्रिभुवनजननी चेतसा चिन्तयामि। दुर्गा सन्त्रायते देवी दुर्गेति गच्छते, प्रबध्ये शरणं देवी दुं दुर्गे दुरितं हरः। जयच्छति बलो राम अश्वश्च महाबलः, राजा जेति सुग्रीवो राघवेणाभिपालितः। नाशोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः, हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। गजाननं कपिध्वजम्बूफलसारभक्षणं उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं मूषिकवाहन मोदकस्त चामरकर्ण विलम्बितसूत्र वामनरूप महेश्वरपुत्र विघ्नविनायक पादनमस्ते। नन्दीश्वर नमस्तुभ्यं साम्बानन्दप्रदायक महादेवेश सेवार्थम् अनुज्ञां धातुमर्षि। गाङ्गेयं वह्निगर्भं शरवणजनितं ज्ञानशक्तिं कुमारं ब्रह्मण्यं स्कन्ददेवं रुद्रतेजस्वरूपं सेनान्यं तारकघ्नं कुर्मचलमतिं कार्तिकेयं षडाशं सुब्रह्मण्यं मयूरध्वजरथसहितं देवदेवं नमामि। शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चभद्रं त्रिनेत्रं दक्षभागे वहन्तं नागं पाशं जघण्टां प्रलयहतं नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। नमस्ते नमस्ते महादेव शम्भो, नमस्ते नमस्ते दयासारसिन्धो, नमस्ते नमस्ते महेश, अन्यथा शरणं नास्ति, त्वमेव शरणं मम, तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर। मुक्ता कुन्देन्दुगौरीं मणिमयमुकुटां रक्तटाटङ्कयुक्ताम् अक्षस्रक्पुष्पहस्ताम् अभयवरकरां चन्द्रचूडां त्रिनेत्रां नानालङ्कारयुक्तं सुरमकुटमणिज्योतितस्वर्णपीठां सानन्दा सुप्रसन्नां त्रिभुवनजननी चेतसा चिन्तयामि। दुर्गा सन्त्रायते देवी दुर्गेति गच्छते, प्रबध्ये शरणं देवी दुं दुर्गे दुरितं हरः। जयच्छति बलो राम अश्वश्च महाबलः, राजा जेति सुग्रीवो राघवेणाभिपालितः। नाशोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः, हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। गजाननं कपिध्वजम्बूफलसारभक्षणम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं मूषिकवाहन मोदकस्त चामरकर्ण विलम्बितसूत्र वामनरूप महेश्वरपुत्र विघ्नविनायक
पादनमस्ते नन्दीश्वर नमस्तुभ्यं साम्बानन्दप्रदायक महादेवेश सेवार्थम् अनुज्ञां धातुमर्षि गाङ्गेयं वह्निगर्भं शरवणजनितं ज्ञानशक्तिं कुमारं ब्रह्मण्यं स्कन्ददेवं रुद्रतेजस्वरूपं सेनान्यं तारकघ्नं कुर्मचलमतिं कार्तिकेयं षडाशं सुब्रह्मण्यं मयूरध्वजरथसहितं देवदेवं नमामि। शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चभद्रं त्रिनेत्रं दक्षभागे वहन्तं नागं पाशं जघण्टां प्रलयहतं नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। नमस्ते नमस्ते महादेव शम्भो नमस्ते नमस्ते दयासार सिन्धो नमस्ते नमस्ते महेश अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर। मुक्ता कुन्देन्दुगौरीं मणिमयमुकुटां रक्तटाटङ्कयुक्ताम् अक्षस्रक्पुष्पहस्ताम् अभयवरकरां चन्द्रचूडां त्रिनेत्रां नानालङ्कारयुक्तं सुरमकुटमणिज्योतितस्वर्णपीठां सानन्दा सुप्रसन्नां त्रिभुवनजननी चेतसा चिन्तयामि। दुर्गा सन्त्रायते देवी दुर्गेति गच्छते प्रपद्ये शरणं देवी दुं दुर्गे दुरितं हरः। जयच्छति बलो राम अश्वश्च महाबलः राजा जेति सुग्रीवो राघवेणाभिपालितः नाशोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। गजाननं कपिध्वजम्बूफलसारभक्षणं उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं मूषिकवाहन मोदकस्त चामरकर्ण विलम्बितसूत्र वामनरूप महेश्वरपुत्र विघ्नविनायक पादनमस्ते नन्दीश्वर नमस्तुभ्यं साम्बानन्दप्रदायक महादेवेश सेवार्थम् अनुज्ञां धातुमर्षि गाङ्गेयं वह्निगर्भं शरवणजनितं ज्ञानशक्तिं कुमारं ब्रह्मण्यं स्कन्ददेवं रुद्रतेजस्वरूपं सेनान्यं तारकघ्नं कुर्मचलमतिं कार्तिकेयं षडाशं सुब्रह्मण्यं मयूरध्वजरथसहितं देवदेवं नमामि। शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चभद्रं त्रिनेत्रं दक्षभागे वहन्तं नागं पाशं जघण्टां प्रलयहतं नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। नमस्ते नमस्ते महादेव शम्भो नमस्ते नमस्ते दयासार सिन्धो नमस्ते नमस्ते महेश अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर। मुक्ता कुन्देन्दुगौरीं मणिमयमुकुटां रक्तटाटङ्कयुक्ताम् अक्षस्रक्पुष्पहस्ताम् अभयवरकरां चन्द्रचूडां त्रिनेत्रां नानालङ्कारयुक्तं सुरमकुटमणिज्योतितस्वर्णपीठां सानन्दा सुप्रसन्नां त्रिभुवनजननी चेतसा चिन्तयामि। दुर्गा सन्त्रायते देवी दुर्गेति गच्छते प्रपद्ये शरणं देवी दुं दुर्गे दुरितं हरः। जयच्छति बलो राम अश्वश्च महाबलः राजा जेति सुग्रीवो राघवेणाभिपालितः नाशोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। गजाननं कपिध्वजम्बूफलसारभक्षणम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं मूषिकवाहन मोदकस्त चामरकर्ण विलम्बितसूत्र वामनरूप महेश्वरपुत्र विघ्नविनायक पादनमस्ते
నందీశ్వర నమస్తుభ్యం సాంబానందప్రదాయక మహాదేవేశ సేవార్థం అనుజ్ఞాం ధాతుమర్సి గాంగేయం వహ్నిగర్భం శరవణజనితం జ్ఞానశక్తిం కుమారం బ్రహ్మణ్యం స్కందదేవం రుద్రతేజస్వరూపం సేనాన్యం తారకఘ్నం కుర్మచలమతిం కార్తికేయం షడాశం సుబ్రహ్మణ్యం మయూరధ్వజరథసహితం దేవదేవం నమామి. శాంతం పద్మాసనస్థం శశిధరమకుటం పంచభద్రం త్రినేత్రం దక్షభాగే వహంతం నాగం పాశం జఘంటాం ప్రళయహతం నానాలంకారయుక్తం స్ఫటికమణినిభం పార్వతీశం నమామి. నమస్తే నమస్తే మహాదేవ శంభో నమస్తే నమస్తే దయాసార సింధో నమస్తే నమస్తే మహేశ అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్యభావేన రక్ష రక్ష పరమేశ్వర. ముక్తా కుందేందుగౌరీం మణిమయ మకుటాం రక్తటాటంకయుక్తాం అక్షస్రక్పుష్పహస్తాం అభయవరకరాం చంద్రచూడాం త్రినేత్రాం నానాలంకారయుక్తం సురమకుటమణి జ్యోతిత స్వర్ణపీఠాం సానంద సుప్రసన్నాం త్రిభువన జననీ చేతసా చింతయామి. దుర్గా సంత్రాయతే దేవి దుర్గేత్ గచ్చతే ప్రబుద్ధి శరణం దేవి దుమ్ దుర్గే దురితం హరః. జయచ్ఛది బలో రామో అశ్వశ్చ మహాబలః రాజా జేతి సుగ్రీవో రాఘవేణాభిపాలితః నాశోహం కోసలేంద్రస్య రామస్య క్లిష్టకర్మణః హనుమాన్ శత్రుసైన్యానాం నిహంతా మారుతాత్మజః. గజాననం కపిద్ధజంబూఫలసారభక్షణం ఉమాసుతం శోకవినాశకారణం నమామి విఘ్నేశ్వరపాదపంకజం సర్వవిఘ్నహరం దేవం సర్వవిఘ్నవివర్జితం సర్వసిద్ధిప్రదాతారం వందేహం గణనాయకం. మూషికవాహన మోదకస్థ చామరకర్ణ విలంబితసూత్ర వామనరూప మహేశ్వరపుత్ర విఘ్నవినాయక పాదనమస్తే. నందీశ్వర నమస్తుభ్యం సాంబానందప్రదాయక మహాదేవేశ సేవార్థం అనుజ్ఞాం ధాతుమర్సి గాంగేయం వహ్నిగర్భం శరవణజనితం జ్ఞానశక్తిం కుమారం బ్రహ్మణ్యం స్కందదేవం రుద్రతేజస్వరూపం సేనాన్యం తారకఘ్నం కుర్మచలమతిం కార్తికేయం షడాశం సుబ్రహ్మణ్యం మయూరధ్వజరథసహితం దేవదేవం నమామి. శాంతం పద్మాసనస్థం శశిధరమకుటం పంచభద్రం త్రినేత్రం దక్షభాగే వహంతం నాగం పాశం జఘంటాం ప్రళయహతం నానాలంకారయుక్తం స్ఫటికమణినిభం పార్వతీశం నమామి. నమస్తే నమస్తే మహాదేవ శంభో నమస్తే నమస్తే దయాసార సింధో నమస్తే నమస్తే మహేశ అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్యభావేన రక్ష రక్ష పరమేశ్వర. ముక్తా కుందేందుగౌరీం మణిమయ మకుటాం రక్తటాటంకయుక్తాం అక్షస్రక్పుష్పహస్తాం అభయవరకరాం చంద్రచూడాం త్రినేత్రాం నానాలంకారయుక్తం సురమకుటమణి జ్యోతిత స్వర్ణపీఠాం సానంద సుప్రసన్నాం త్రిభువన జననీ చేతసా చింతయామి. దుర్గా సంత్రాయతే దేవి దుర్గేత్ గచ్చతే ప్రబుద్ధి శరణం దేవి దుమ్ దుర్గే దురితం హరః. జయచ్ఛది బలో రామో అశ్వశ్చ మహాబలః రాజా జేతి సుగ్రీవో రాఘవేణాభిపాలితః నాశోహం కోసలేంద్రస్య రామస్య క్లిష్టకర్మణః హనుమాన్ శత్రుసైన్యానాం నిహంతా మారుతాత్మజః. గజాననం కపిద్ధజంబూఫలసారభక్షణం ఉమాసుతం శోకవినాశకారణం నమామి విఘ్నేశ్వరపాదపంకజం సర్వవిఘ్నహరం దేవం సర్వవిఘ్నవివర్జితం సర్వసిద్ధిప్రదాతారం వందేహం గణనాయకం. మూషికవాహన మోదకస్థ చామరకర్ణ విలంబితసూత్ర వామనరూప మహేశ్వరపుత్ర విఘ్నవినాయక పాదనమస్తే. నందీశ్వర నమస్తుభ్యం
साम्बानन्दप्रदायक महादेवेश सेवार्थम् अनुज्ञां धातुमर्षि गाङ्गेयं वह्निगर्भं शरवणजनितं ज्ञानशक्तिं कुमारं ब्रह्मण्यं स्कन्ददेवं रुद्रतेजस्वरूपं सेनान्यं तारकघ्नं कुर्मचर्मतिं कार्तिकेयं षडाश्यं सुब्रह्मण्यं मयूरध्वजरथसहितं देवदेवं नमामि। शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चभद्रं त्रिनेत्रं दक्षभागे वहन्तं नागं पाशञ्चघण्टां प्रलयहतं नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। नमस्ते नमस्ते महादेव शम्भो, नमस्ते नमस्ते दयासारसिन्धो, नमस्ते नमस्ते महेश, अन्यथा शरणं नास्ति, त्वमेव शरणं मम, तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर। मुक्ता कुन्देन्दुगौरीं मणिमयमुकुटां रक्तटाटङ्कयुक्ताम् अक्षस्रक्पुष्पहस्ताम् अभयवरकरां चन्द्रचूडां त्रिनेत्रां नानालङ्कारयुक्तं सुरमकुटमणिज्योतितस्वर्णपीठां सानन्दां सुप्रसन्नां त्रिभुवनजननी चेतसा चिन्तयामि। दुर्गा सन्त्रायते देवी दुर्गेति कथ्यते, प्रबध्ये शरणं देवी दुं दुर्गे दुरितं हरः। जयेच्छति बलो रामो अश्वश्च महाबलः, राजा जेति सुग्रीवो राघवेणाभिपालितः, नासोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः, हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः।